दशमस्कन्धः अतैकोननवतितमोऽध्यायः 89th chapter. श्रीशुक उवाच सरस्वत्यास्तटे राजन् ऋषयः सत्रमासत वितर्कः समभूतेषाम् त्रिषु अधीशेषु को महान् तस्य जिज्ञासया ते वै भृगुम् ब्रह्मसुतम् नृप तन्यप्ते प्रेषयामासु सोऽभ्यगात् ब्रह्मणः सभाम् न तस्मै प्रह्वणम् स्तोत्रम् चक्रे सत्त्वपरीक्षया तस्मै चुक्रोध भगवान् प्रज्वलन् स्वेन तेजसा स आत्मन्युत्थितम् मन्युम् आत्मजायात्मना प्रभुः अशीशमद्यतावन्निम् स्वयोन्यावारिणात्मभूः ततः कैलासमगमते सतम् देवो महेश्वरः परिरब्धुम् समारेभे उत्थाय भ्रातरम् मुदा नैचत्वम् अस्युत्पदग इति देवश्चुकोपः शूलमुद्यम्य तम् हन्तुम् आरेभे तिग्मलोचनः पतित्वा पादयोर्देवी सान्त्वयामास तम् गिरा अतो जगाम वैकुण्ठम् यत्र देवो जनार्दनः
शयानं श्रिय उत्सङ्गे पदा वक्षस्य ताडयत् तत उत्थाय भगवान् सकलक्ष्म्या सतां गतिः स्वतल्पादवरुह्याचननाम शिरसा मुनिम् आहते स्वागतं ब्रह्मण्य निषीदात्रासने क्षणम् अजानतामागतान् रक्षन्तुमर्हत नः प्रभो अतीव कोमलौ तात चरणौ ते महामुने इत्युक्त्वा विप्रचरणौ मर्दयन् स्वेन पाणिना पुनीः सह लोकं मां लोकपालांश्च मद्गतान् पादोदकेन भवतः तीर्थानां तीर्थकारिणा अद्याहं भगवल्लक्ष्म्या आसमेकान्तभाजनम् वत्सि अत्युरसि मे भूतिः भवत्पादहतां हसः श्रीशुक उवाच एवं ब्रुवाणे वैकुण्ठे भृगुस्तन्मन्द्रया गिरा निर्वृतस्तर्पितस्तूष्णीं भक्त्युत्कण्ठोऽश्रुलोचनः पुनश्च सत्रमाव्रज्य मुनीनां ब्रह्मवादिनाम्
स्वानुभूतमशेषेण राजन् भृगुरवर्णयत्। तन्निशम्यात मुनयः विस्मिता मुक्तसंशयाः। भूयां संश्रद्धधुर्विष्टुं यतः शान्तिर्यथो भयम्। धर्मः साक्षाद्यतो ज्ञानं वैराग्यं च तदन्वितम्। ऐश्वर्यं च अष्टधा यस्मात् यशश्चात्ममलापहम्। मुनीनां यस्तदण्डानां शान्तानां समचेतसाम्। अकिञ्चनानां साधूनां यमाहुः परमां गतिम्। तत्त्वं यस्य प्रिया मूर्तिः ब्राह्मणास्तु अष्टदेवताः। भजन्ति अनाशिषः शान्ता यं वा निपुणबुद्धयः। त्रिविधा कृतयस्तस्य राक्षसासुरासुराः। गुणिन्या मायया सृष्टाः तत्त्वं तत्तीर्थसाधनम्। श्रीशुक उवाच एवं सारस्वता विप्राणिनां संशयनोत्तये पुरुषस्य पदाम्बोजसेवया तद्गतिं गताः।
सूत उवाच इत्येतन्मुनितनयास्य पद्मगन्धपीयूषम् भवभयभित्परस्य पुंसः सुश्लोकम् श्रवणपुटैः पिबत्यभीक्ष्णम् पान्तोध्वभ्रमणपरिश्रमम् जहाति श्रीहरये नमः।